हरि ओम्। तर्हि सम्यक् उक्तवती। 12 अध्यायः श्रूयते ध्वनिः? महोदय श्रूयते। तर्हि अत्र 12 अध्याये श्रद्धा वा भक्तियोगः इति विषये अधिकः उक्तः अस्ति। भक्ति किमर्थम् एतत् महत्त्वपूर्णमस्ति। एकनिमिषम्। भवती सम्यक् उक्तवती। तस्य प्रारम्भः कथं जातः, षष्ठे अध्याये किम् उक्तम्, अनन्तरं तत्र अपि यः भक्तः सगुणरूपस्य वा निर्गुणरूपस्य पूजनं करोति कः श्रेष्ठः, सम्यक् उक्तवती सर्वं। तर्हि तत्र भगवान् वदति तत्र भेदः एव नास्ति। यः श्रेष्ठः यः सगुणरूपस्य पूजनं करोति सः भक्तः श्रेष्ठः। किमर्थं? सः मार्गः सुलभः अस्ति, सर्वेषां कृते उपलब्धः सुलभः मार्गः अस्ति। अतः सः मार्गः अधिकः अधिकः उत्तमः। तर्हि तदर्थम् अन्यथा अन्ये अपि सन्ति, तेषां कृते अपि तत् सुलभमस्ति एव मोक्षप्राप्तिः। ये निर्गुणरूपस्य पूजनं कुर्वन्ति तेषां कृते अपि मोक्षप्राप्तिः तु भवति, किन्तु सः मार्गः कण्टकेन युक्तः, कण्टकैः युक्तः अस्ति। सर्वेषां कृते सुलभः मार्गः नास्ति। तर्हि एषः सुलभः मार्गः, एतेन अपि तत्सर्वं प्राप्यते। तदर्थं किम् आवश्यकमस्ति? तस्य अनन्या भक्ति आवश्यकी अस्ति। भगवतः अनन्या भक्ति तत्सर्वं तेन करणीयमस्ति। तदर्थं किं भगवतः मूलं स्वरूपं ज्ञातव्यम्। तदर्थं किम् आवश्यकमस्ति? ज्ञानम् आवश्यकं, ज्ञानमार्गः आवश्यकः। किन्तु तद् यदि शक्यं नास्ति तर्हि कथं शक्यं भवति? यदि मनसः स्थिरता आवश्यकी अस्ति, मनसः स्थिरता, बुद्धेः स्थिरता, बुद्धियुक्ता करणीया। एतत् सर्वं कथं शक्यमस्ति? तदर्थं एषा किं योगमार्गः उक्तः अस्ति, पतञ्जलियोगमार्गः। सः मार्गः उत्तमः। तेन एव ध्यानं कृत्वा एतत् सर्वं चिन्तनं कृत्वा शक्यमस्ति। किन्तु तत् अभ्यासेन यदि सहजतया शक्यं नास्ति, तदर्थम् अभ्यासः आवश्यकः। अभ्यासः इत्युक्ते पतञ्जलियोगः वा हठयोगः। हठयोगेन वा पतञ्जलियोगमार्गेण तत् शक्यमस्ति। एतत् ज्ञानं तदपि शक्यं नास्ति सर्वेषां कृते। सर्वे हठयोगिनः तु न भवन्ति वा पतञ्जलियोगिनः अपि सर्वे भवितुं न शक्नुवन्ति। तर्हि किं करणीयं? तर्हि किमपि न करणीयं, कर्मयोगः आचरणीयः। यद् यद् नियतं कर्म अस्ति, यत्र भवान् अस्ति तत्र एव कार्यं करोतु। यत् कार्यं दत्तमस्ति तत् कार्यमेव करोतु। तर्हि कर्मयोगः आचरणीयः। कर्मयोगः फलाशां त्यक्त्वा निष्कामकर्म इति। आणि तदपि शक्यं नास्ति तर्हि किं कार्यं केवलं भगवतः कृते सर्वं फलं भगवतं समर्प्य कर्म करोतु। तदपि योग्यमेव अस्ति। तेनापि भगवत प्राप्ति भवितुम् अर्हति। एतत् सर्वं भगवान् तत्र उक्तवान्। अनन्तरं यथा भगवती सम्यक् वर्णनं कृतवती, तस्य भक्तस्य वर्णनम् अस्ति अन्ते। कीदृशः भक्तः श्रेष्ठः। भक्तस्य यः भक्तः अस्ति, तर्हि केवलं भक्तः यदि वदामः तर्हि कथं ज्ञातुं शक्नुमः? तर्हि तस्य वर्तनं कथं दृश्यते तेन ज्ञातुं शक्नुमः। डेफिनेशन् आफ् भक्त भक्तः कीदृशः अस्ति, एते गुणाः यस्मिन् अस्ति सः भक्तः इति सर्वम् उक्त्वा 12 अध्यायः समाप्तः। उत्तमम्। भक्तियोगः नाम अस्ति तस्य। अग्रे 13 14 केनापि न स्वीकृतः। इदानीं चन्द्रकान्त महोदय 15 नमो नमः सर्वेभ्यः। अहं चन्द्रकान्त। 15 मराठी मध्ये लिखित्वा
मित्रस्य सहाय्येन अनुवादं कृत्वा प्रस्तुतं प्रयत्नं करोमि। भगवद्गीतायां पञ्चदशोऽध्यायः पुरुषोत्तमयोग इति नाम्ना प्रसिद्धः। प्रथमं तु वदामि, अनुवादः न करणीयः, चिन्तनमेव संस्कृतेन करणीयम्। अतः संस्कृतभारत्याः मूलम् उद्दिष्टं गीतायाः अध्ययनं नास्ति। संस्कृतस्य अध्ययनम् आवश्यकमस्ति। गीतायां प्रयत्नं किमपि भवेत्। प्रयत्नं करोमि प्रयत्नं हाँ, करोमि। हाँ। तस्मिन् अध्याये भगवान् श्रीकृष्णः अश्वत्थवृक्षेण जगत् उपमायति। य अविनाशी इत्यर्थः न मर्त्यः इति। अस्य वृक्षस्य मूलम् ऊर्ध्वशाखा च अधः प्रसृताः सन्ति। एताः शाखाः पत्रैः दृढतया धारिताः भवन्ति। वेदरूपाः आसक्तिः, मोहः, कामः इत्यादि वस्तूनि च। अस्मिन् अध्याये श्रीकृष्णेन आत्मानं पुरुषोत्तम इति परमात्मा इत्यर्थः सम्बोधितः। न कश्चित् एतत् पुरुषं जितुम् अर्हति, स च संसारस्य प्रजापति, पालकः, नाशकः च। कृष्णेन उक्तं यत् संसारभ्रमात् निर्गत्य अर्थात् आसक्तिमोहकामात् दूरं गच्छति, सः एव व्यक्तिः यथार्थतया पुरुषोत्तमं प्राप्तुं शक्नोति इति। धन्यवादः। अस्तु। तर्हि पञ्चमोऽध्याय, तस्य उपस्थापनं कथमागतः एषः। तर्हि एकं निमिषः। अस्तु। तर्हि अत्र पञ्चदशोऽध्यायः कथम् आगतः, तर्हि तस्य पार्श्वपृष्ठभूमिका। तर्हि प्रथमं तु भगवता मूलं स्वरूपं ज्ञातुं ज्ञानविज्ञानविषयस्य प्रारम्भः जातः सप्तमे अध्याये। अष्टमे अध्याये अपि तद् उक्तं। तर्हि नवमे अध्याये किञ्चित् भक्तिविषयः उपस्थापितः। तत्र भक्ति अपि आवश्यकी, श्रद्धा आवश्यकी, विश्वासः आवश्यकः। अतः नवमः अध्यायः आगतः। पुनः तस्य दशमे अध्याये, एकादशे अध्याये तस्य स्वरूपं विषये किञ्चित् सगुणरूपस्य विषये चिन्तनं जातं। पुनः तत् त्रयोदशे अध्याये पुनः तत्तु केवलं मूलं स्वरूपं ज्ञानं विज्ञानम् इति विषयः पुनः आगतः त्रयोदशे अध्याये। तत्र पराप्रकृति अपराप्रकृति इति सर्वं सप्तमे अध्याये यद् उक्तम् आसीत् तत् अस्ति। सर्वाणि भूतानि यत्र यत्र निर्जीवसृष्टि सजीवसृष्टि, तर्हि निर्जीवसृष्टिमध्ये यद् यद् दृश्यते सर्वं तस्य प्रत्येकं वस्तोः मूलं तत्त्वं किं, तत् मूलं तत्त्वं यदस्ति तत् ब्रह्मतत्त्वं। तदेव सजीवसृष्टिमध्ये अपि समानमेव अस्ति। पिण्डितेच ब्रह्माण्डी, यद् सर्वासु भूतेषु यदस्ति, सर्वेषु वस्तुषु यदस्ति तदेव शरीरेषु अपि अस्ति इति वक्तुम् इति दर्शयितुं त्रयोदश अध्यायस्य प्रारम्भः जातः। क्षराक्षरविचारः आदौ सप्तमे अध्याये क्षराक्षरविचारः जातः। क्षर तथा अक्षर। क्षर इत्युक्ते यद् नष्टं भवति, अक्षर इत्युक्ते यत् नित्यमस्ति, कदापि नष्टं न भवति। तत् क्षराक्षरविचारः सप्तमे अध्याये उक्तः। अनन्तरं समानः विचारः क्षेत्रक्षेत्रज्ञविचारः अस्ति इति दर्शयितुम् अत्र क्षेत्रक्षेत्रज्ञविचारः आगतः। क्षेत्रक्षेत्रज्ञविषये अत्र उक्तमस्ति। क्षेत्रम् इत्युक्ते शरीरं, क्षेत्रज्ञः इत्युक्ते शरीरे स्थिताः। शरीरं तु नित्यं नास्ति, अनित्यमस्ति, नश्वरमस्ति, किन्तु शरीरे यत् आत्मारूपेण मूलतत्त्वमस्ति तत् नित्यमस्ति, तत् क्षेत्रज्ञरूपेण अस्ति। एतत् सर्वं क्षेत्रक्षेत्रज्ञविचारः त्रयोदशे अध्याये आगतः।
तर्हि यदि मूलं तत्त्वमेव समानमस्ति तर्हि ईदृशी विविधता कथं दृश्यते? तदर्थं चतुर्दशोऽध्यायस्य प्रारम्भः जातः। एतत् सर्वम् एकमेव मूलतत्त्वं, ततः एव सर्वा सृष्टिः आगता। तर्हि अत्र विविधता कथं दृश्यते, किमर्थम् आगता इति स्पष्टीकर्तुं चतुर्दशोऽध्यायः आगतः। एषा त्रिगुणात्मका प्रकृतिः अस्ति, तस्य त्रिगुणानां मिश्रणेन एतत् सर्वम् आगतम् इति वक्तुं चतुर्दशोऽध्यायः जातः। पञ्चदशोऽध्यायः पुनः तस्य एव दृढीकरणार्थं पञ्चदशोऽध्यायः अस्ति। इदानीं तद् ज्ञानविज्ञानविषयः अग्रे नीतः अस्ति पञ्चदशोऽध्याये। तत्र एषः संसारवृक्षः चतुर्दशे अध्याये सृष्टेः विस्तारः जातः। तर्हि विस्तारं यदा विस्तारः भवति तदा कीदृशं स्वरूपं प्राप्नोति, तस्य प्रारम्भः पञ्चदशोऽध्याये भवति। तर्हि एतत् संसारवृक्षः, एषः संसारवृक्षः कथमस्ति तस्य वर्णनम् आदौ पञ्चदशोऽध्याये अस्ति। एतस्य मूलं तु एकमेव ब्रह्मतत्त्वं, ततः एव अतः मूलम् उपरि अस्ति। अनन्तरं तस्य त्रिगुणात्मका प्रकृतिः अस्ति, तस्याः शाखाः सन्ति, तेन विस्तारः भवति। वेदाः तस्य पोषणं कुर्वन्ति, अतः ते पर्णरूपाणि तत्र सन्ति। एतत् सर्वम् उक्त्वा मनुष्यः एतस्मिन् वृक्षे बद्धः। कथं बद्धः अस्ति? मनुष्यः कर्मणा बद्धः अस्ति। मनुष्यः कर्म करोति, कर्माणि करोति, अतः तेन कर्मणा बन्धनं भवति। अतः तेन सः एते वृक्षे बद्धः भवति। तस्य पूर्णतया मूलं प्रति यद्गत्वा न निवर्तन्ते तद् मम यत् परमदानम् अस्ति, तत्र सः गन्तुं न शक्नोति। तर्हि तद् गन्तुं किम् आवश्यकं, कथं ते तत्र गन्तव्यं? तदर्थं भगवान् वदति एतस्य वृक्षस्य छेदनम् आवश्यकमस्ति। यदा वृक्षस्य छेदनं भविष्यति तदा एव तद् मूलं तत्त्वं प्राप्तुं शक्नोति। तर्हि तदर्थं किम् आवश्यकमस्ति? वृक्षस्य छेदनम् आवश्यकं। वृक्षस्य छेदनं कथं करणीयं? तदस्य शस्त्रं तु आवश्यकम् अस्ति। तस्य कृते अपि शस्त्रमस्ति। कीदृशं शस्त्रं? तर्हि तत् निष्काम असङ्ग, यत्र लेपः न भवेत्, अलिप्तता भवेत्, कुत्रापि सङ्गः न भवेत्, तद् असङ्ग इति शस्त्रं यदा अस्ति, तेन इत्युक्ते यद्यत् कर्म क्रियते वा कर्माणि क्रियन्ते तानि सर्वाणि कर्माणि फलाशां त्यक्त्वा सङ्गं त्यक्त्वा निष्कामभावनया, इत्युक्ते निष्कामकर्मयोगः आचरणीयः। तेन शस्त्रेण एतस्य वृक्षस्य छेदनं भवति, तेन मूलतत्त्वं प्रति गन्तुं शक्नोति, इत्युक्ते मोक्षप्राप्तिः भवति। तर्हि मोक्षप्राप्तिम् इच्छति तर्हि किम् आवश्यकम्? एतस्य संसारवृक्षस्य छेदनम् आवश्यकम्। अन्यथा असङ्गशस्त्रेण यदि तस्य छेदनं न भवति तर्हि पुनः पुनः तस्य यथा पर्णानि पर्णानि वा शाखाः यदि जीर्णाः भवन्ति पतन्ति, पुनः नूतनाः आगच्छन्ति, तथैव मनुष्यः अत्र एव पुनः एकं जन्म गच्छति, नूतनं जन्म प्राप्नोति। उत्तमं कर्म करोति तर्हि उपरि गच्छति, अन्यथा तस्य शाखा उपरि गच्छति, अन्यथा मध्ये तिष्ठति वा अधः गच्छति। तादृशं यथा कर्म तथा तत् प्राप्नोति, किन्तु तेन बन्धनमुक्तिः न भवति। तदर्थम् असङ्गशस्त्रम् आवश्यकम्। असङ्ग इत्युक्ते कर्मफलं त्यक्त्वा, फलाशां त्यक्त्वा, आसक्तिं त्यक्त्वा निष्कामकर्मयोगः आचरणीयः। समबुद्ध्या निष्कामकर्मयोगः आचरणीयः, इत्युक्ते ज्ञानमूलकं भक्तिप्रधानं कर्मयोगः यदि आचर्यते तर्हि तेन एव एतस्य वृक्षस्य छेदनं भूत्वा तत्र ब्रह्मतत्त्वं प्रति गन्तुं शक्नोति, इत्युक्ते मोक्षप्राप्तिः भवति। तर्हि तस्य अनन्तरं तस्य स्वरूपं तस्य अधिकं वर्णनं कृतमस्ति अग्रे। तर्हि मम तत्त्वं किम् अस्ति? अहं तु पराप्रकृतिमध्ये, तर्हि
अपरा प्रकृतिमध्ये यद् अस्ति सूर्यः चन्द्रः वा ते स्वयं तेषां प्रकाशः एव अहम् अस्मि, ताम् अहमेव प्रकाशयामि, ते मम कृते कथं प्रकाशयन्ति, तर्हि ते अपि मां प्रकाशयन्तुं न शक्नुवन्ति। अहमेव सर्वेषु शरीरे अस्मि, अहमेव पचनं करोमि, अहमेव सर्वेषां पोषणं धारणं पोषणं वर्धनं सर्वम् अहमेव करोमि। अहमित्युक्ते तद् ब्रह्मतत्त्वं, तस्य तदपि पूर्णतया स्वयं न करोति, कारयति सर्वम्। एतत् सर्वं भगवान् वदति। तर्हि सर्वत्र यद्यदस्ति पृथिव्यां तत् सर्वत्र अहमेव, पृथ्वी अपि तस्य धारणमपि अहमेव करोमि। अन्यथा तत्र केवलं राशि अस्ति, धूलिराशि, कि तस्य सामर्थ्यं नास्ति, तस्य सामर्थ्यमपि मत् एव अस्ति। अतः एतत् सर्वम् उक्त्वा तर्हि सर्वत्र अहम् अस्मि। एतस्य पुनः तत्र यत् द्वौ पुरुषौ इत्युक्ते तस्य वर्णनमस्ति। एता प्रकृति एकः पुरुषः, अव्यक्ता अक्षरः, एतत् प्रथमं तु क्षरा प्रकृति इति एकः पुरुषः, अव्यक्ता प्रकृति इत्युक्ते साम्यावस्थायां या प्रकृतिः अस्ति इति द्वितीयः पुरुषः इति तत्र उक्तः अस्ति। किन्तु पुरुषोत्तमः तु तत्परः इत्युक्ते परा प्रकृतिमध्ये अस्ति, तद् भिन्नः। एतत् सर्वम् अपरा प्रकृतिमध्ये, परा प्रकृति इति पुरुषोत्तमः पुरुषः भिन्नः, यस्मादेव सर्वस्य निर्माणं भवति, सः पुरुषोत्तम इति नाम्ना प्रसिद्धः। अतः ये जनाः येषां मोहः गतः, ये असम्मूढाः ज्ञानिनः, ते एव पुरुषोत्तमं जानन्ति, भजन्ति, सर्वभावेन भजन्ति, ते तस्यैव चिन्तनं कुर्वन्ति, तर्हि ते एव मोक्षप्राप्तिं प्राप्नुवन्ति। अतः एतत् यत् सर्वशास्त्रम् अर्जुनस्य कृते वदति, एतत् सर्वं यत् गुह्यतमं शास्त्रमस्ति, एतत् तद् उक्तमस्ति भगवता, तत् ज्ञात्वा सर्वं कृतकृत्यः भवतु इति 15 तर्हि अत्र ज्ञानविज्ञानस्य विषये दृढीकरणं कृतमस्ति। ज्ञानविज्ञानविषयः समाप्तः अपि अत्र भवति। अस्तु, अग्रे वृषाली भगिनी, 16 वृषाली भगिनी। आम्, नमो नमः महोदयः। अहं षोडशोऽध्यायस्य सारः वदामि। दैवासुरसम्पदविभागयोग नाम्नः 16 अध्याये दैवी सम्पद आसुरी सम्पद च वर्णनं कृतम् अस्ति। प्रथमं तु दैवी सम्पद 26 लक्षणानि उक्तानि सन्ति। अनन्तरं राक्षसी सम्पत्तिं प्राप्तस्य मनुष्यस्य प्रमुखानि लक्षणानि उक्तानि सन्ति। दैवी सम्पद संसाररूपं बन्धनं नाशयति, आसुरी तु तद् एव बन्धनं जनयति। अर्थात् दैवी गुणसम्पन्नाः जनाः मोक्षं प्राप्नुवन्ति, राक्षसगुणसम्पन्नाः तु अधोगति प्राप्नुवन्ति इति तयोः फलम् अपि उक्तं वर्तते। एकस्मात् श्लोकतः 5 श्लोके पर्यन्तं दैवी सम्पत्त्याः तथा असुरी सम्पत्त्याः वर्णनम् अस्ति। दैवी सम्पत्त्यां भयस्य अभावः, अंतःकरणस्य निर्मलता, ध्यान योग व्यवस्थितिः, पूजा, तद्वत् अग्निहोत्रादि उत्तमं कर्मणः आचरणं कुर्वन्ति। कायया वाचया मनसा केन अपि दुःखं न ददाति। अहिंसा, अक्रोधः, त्यागः, भूतेषु दया, अचापलम् आदि दैवी सम्पदम् अभिजातस्य एतानि पुरुषस्य लक्षणानि सन्ति। त्वं दैवी सम्पदम् अभिजातः असि, दैवी सम्पदा एव निर्माता असि
इति श्रीकृष्णः अर्जुनाय अकथयत्। दम्भः दर्प च अभिमान च क्रोधः च अज्ञानम् एव एते सर्वे असुरी सम्पदम् अभिजातस्य पुरुषस्य लक्षणानि सन्ति। दैवी सम्पत् विमोक्षाय तथा बन्धनाय अस्ति। असुरी सम्पदं निबन्धाय तथा संसाराय अस्ति। जगति मनुष्य सृष्टिः द्विविधा प्रकारस्य प्रकृतेः स्तः। दैवी प्रकृतेः च आसुरी प्रकृतेः च। तदनन्तरम् असुरगुणसम्पन्नान् जनानां विस्तृतं वर्णनम् अस्ति। यथा एते जनाः धर्मे प्रवृत्तिं न जानन्ति, अधर्मात् निवृत्तिं च जानन्ति। कायिकं, वाचिकं, मानसिकं च इति यत् त्रिविधं शौचं तत् तेषु न सम्भवति। ते जनाः वदन्ति अस्मिन् लोके सत्यार्थ प्रतिपादकाः वेदपुराण आदयः प्रमाणानि नास्ति। लोकेस्मिन् न कः अपि नियामकः अस्ति। ते अप्रतिष्ठम् असत्यं चिन्तयति। तेषां दृष्टि उग्रकर्माणः अस्ति। ते अप्रतिष्ठम् असत्यं चिन्तयति। चिन्तयति। ते अहं सर्वे सुखसाधनैः उपेतः, अहम् एव बलवानः, अहम् एव सुखी च, अहं धनिकः च। एतादृश मम अन्यः सदृशः नास्ति। अहं यज्ञं करिष्यामि, अहं दानं करिष्यामि, अहं सन्तोषं प्राप्स्यामि इति च स्वच्छन्दं कथयन्तः अविवेकेन भ्रान्ताः विषयभोगे आसक्ताः विषये भोगे आसक्ताः च अनर्थकारिणा ते नरके निपतन्ति। अध्याय अन्ते भगवान् वदति कामः, क्रोधः तथा लोभः एतत् नरकस्य त्रिविधं द्वारं वर्तते। एतत् त्रयं त्यक्त्वा यः जनः सत्कर्म आचरति सः परमां गतिं याति। यः पुरुष शास्त्रसम्मतं मार्गं विहाय स्वच्छन्द आचरणं करोति तस्य कार्यसिद्धिः सुखं मोक्षं च न भवति। तस्मात् किं कर्तव्यं किञ्च न अकर्तव्यम् इति संशये एव प्रमाणम् एवं मत्वा त्वं शास्त्रविधानोक्तं कर्म कर्तुम् अर्हसि। धन्यवादः महोदय। सम्यक्। षोडशोऽध्याये इदानीं तत्त्वज्ञानं तु अधिकं नास्ति, पुनः एकवारं वर्णनमेव अस्ति। तत्र षोडशोऽध्याये सप्तदशोऽध्याये वर्णनमस्ति। पञ्चदशोऽध्यायपर्यन्तं ज्ञानविज्ञानविषये यत् तत्त्वज्ञानमासीत् तत् सर्वं समाप्तं भवति। तत्र पराप्रकृति अपराप्रकृति ज्ञानं विज्ञानम् एतत् सर्वं पञ्चदशे अध्याये समाप्तं। तर्हि चतुर्दशे अध्याये उक्तम् आसीत् सृष्टेः तत्र विविधता कथं दृश्यते इति तत्र चतुर्दशे अध्याये वर्णनं कृतमस्ति गुणत्रय विभागयोगो नाम। तर्हि त्रयाणां गुणानां मिश्रणेन सर्वं भवति इति तु अस्ति एव, किन्तु तत्र जनानां विभागः द्विधा अस्ति। द्विधा प्रकारद्वयम् अस्ति। तर्हि केचन जनानां वर्तनं किञ्चित् भिन्नम् अस्ति, केचन जनानां वर्तनं किञ्चित् भिन्नम् अस्ति। तर्हि तत्र एते भेदाः किमर्थं भवन्ति? तर्हि त्रिगुणात्मका तु अस्ति प्रकृतिः, किन्तु तस्य केचन जनाः तेषु तमोगुणस्य उत्कर्षः अधिकं भवति। तत्र तेषां स्वातन्त्र्यम् अस्ति, सत्त्वगुणस्य उद्धारः करणीयं, किन्तु ते न कुर्वन्ति।
येषु तमोगुणस्य वर्धनम् अधिकमस्ति, आधिक्यम् अधिकमस्ति, तेषां वर्तनं कथं दृश्यते तस्य वर्णनम् अत्र अस्ति। असुरी जनाः ते सन्ति आणि येषां सत्त्वगुणस्य आधिक्यं ये कुर्वन्ति तेषां वर्तनं सुराः ये जनाः सन्ति तथा दैवाः जनाः तादृशं तेषां वर्तनमस्ति। अतः तस्य वर्णनं भवती सम्यक् कृतवती। एतत् सर्वं असुरः जनाः कथं, सुरः जनाः कथं, तेषां सर्वं वर्णनं सम्यक् कृतवती। के गुणाः तत्र भवन्ति इति सर्वं सम्यक् उक्तम्। अत्र अनन्तरं एतत् सर्वं कामक्रोध एतत् किमर्थं ते कुर्वन्ति तत्र एते सर्वे तमोगुणस्य आधिक्यं किमर्थं भवति, किमर्थं वर्धते, तर्हि तेषु एते गुणाः सन्ति। तर्हि नरकस्य द्वारमस्ति एतत् कामः क्रोधः तथा लोभः। लोभ। काम क्रोध तथा लोभः एतत् त्रयं यदस्ति तत् शत्रुः। तर्हि तेन किं भवति, तत् स्वर्गस्य नरकस्य द्वारमस्ति। इत्युक्ते तेषु अधीनः तेषां कृते कामः अस्ति, न प्राप्यते तर्हि लोभः भवति, न प्राप्यते तर्हि क्रोधः भवति, तेन सर्वं विनाशः भवति। ध्यायते विषयान् पुंसः संगात् तेषु उपजायते, संगात् जायते कामः, कामात् क्रोधो विजायते, क्रोधात् भवति सम्मोहः, सम्मोहात् स्मृतिविभ्रमः, स्मृतिभ्रंशात् बुद्धिनाशः, बुद्धिनाशात् प्रणश्यति, सर्वनाशः भवति। अतः ये तादृशं तस्य उपरि नियन्त्रणं कुर्वन्ति तेषां कृते स्वर्गप्राप्तिः भवति, अनन्तरं तेषां कृते मोक्षप्राप्तिः भवति, केवलं न स्वर्गप्राप्तिः। अतः एतद् नरकस्य यत् त्रयद्वारमस्ति तस्य विषये उक्त्वा तत् त्यक्तव्यम् इति। पुनः तत् कृत्वा अपि भगवता यत् किमपि तत् करणीयं तत् पुनः शास्त्रविधिम् उत्सृज्य शास्त्रमपि आवश्यकं। किमस्ति, किं योग्यं किम् अयोग्यं केन वक्तव्यं। पुणेकरः वदति अतः एव युक्त योग्यं वा न, वा अतः रामचन्द्रमहोदयः वदति अतः योग्यं वा न, तर्हि तत्र किमपि तु प्रमाणम् आवश्यकम्। अति प्रमाणं किं, शास्त्रम् इति प्रमाणं। शास्त्रे यद्यद् उक्तमस्ति तत्र शास्त्रेण यद्यद् उक्तमस्ति तद् तया पद्धत्या करणीयम्। एतत् सर्वं महत्त्वपूर्णं। तर्हि शास्त्रस्य महत्त्वमत्र उक्तमस्ति। किमस्ति शास्त्रं किमर्थम् आवश्यकं, कुत्र प्रमाणम् आवश्यकमस्ति, यद् इदानीम् अहं करोमि तद् योग्यमस्ति वा अयोग्यमस्ति, एतद् मया करणीयं वा न करणीयं। यथा अर्जुनस्य विषये अर्जुनस्य सम्भ्रमः आसीत्, एतद् युद्धं मया करणीयं वा न करणीयं, तादृशं यदा भवति सम्भ्रमः कार्याकार्यव्यवस्थितौ, कार्यं वा अकार्यं, योग्यं वा अयोग्यं, करणीयं वा न करणीयम्, एतस्य व्यवस्था यदा करणीया अस्ति, निश्चयः करणीयः अस्ति, निर्णयः करणीयः अस्ति, तदा किं करणीयं, तदा कस्य श्रोतव्यं। यदि वयं ये दुर्जनाः सन्ति तेषां यदि वयं शृण्मः तर्हि किं ते वदन्ति एव एतदेव योग्यं तदर्थं शास्त्रेण किम् उक्तमस्ति तद् द्रष्टव्यं। शास्त्रं प्रमाणं कृत्वा किं योग्यं किम् अयोग्यम् एतस्य निर्णयः करणीयः आणि तेन निर्णयेन तत् कर्म करणीयम्। एतत् कर्म मया करणीयं वा न करणीयं, यथा एतत् धर्म्यं युद्धं मया करणीयं वा न करणीयम् इति अर्जुनस्य प्रश्नः अस्ति। तस्य कृते उत्तरमस्ति भगवतः, न भवतः कृते अपि सर्वेषां कृते अपि एतदेव अस्ति। एषा एव मम निर्णयः, आदेशः, किं यत् शास्त्रेण उक्तमस्ति तद् अनुसृत्य तत् योग्यायोग्य इति निर्णयः करणीयः, तत् कर्म करणीयम् इति उक्त्वा षोडशोऽध्यायस्य समाप्तिः। अतः एतत् सम्यक् अस्ति सर्वं सुराणाम् असुराणां वर्णनम् इति। अस्तु, अत्र स्थगयामः। सप्तमोऽध्यायः केनापि न स्वीकृतं, सप्तदशोऽध्यायः। अग्रिमे वर्गे यत् अवशिष्टमस्ति तत् स्वीकुर्वन्तु। सोमवासरे
अनन्तरं सोमवासरे किञ्चित् समयपर्यन्तमेव स्वीकुर्मः। अनन्तरं गुरुवासरे अष्टादशोऽध्यायस्य प्रारम्भं कुर्मः। किञ्चित् अहं वदामि अत्र सर्वे उत्तमः प्रयत्नः सर्वैः कृतः अस्ति। अत्र किञ्चित् अवधानम् आवश्यकमस्ति। के कांश्चन वा काञ्चन विहाय वा केचन काञ्चन विहाय वा काश्चन विहाय ये सर्वे उक्तवन्तः तेषां भाषाशुद्धिः महत्त्वपूर्णा अस्ति। विभक्तेः योजना सम्यक् योजना न जाता, कुत्रचित् बहवः दोषाः अभवन्। संकल्पना स्पष्टा अस्ति इदानीं सर्वेषां कृते। भगवद्गीतायां किम् उक्तमस्ति तस्य विषये इदानीं स्पष्टता अस्ति, किन्तु तत् न पर्याप्तमस्ति। किमस्ति, अस्माकं मूलं गीतायां किम् उक्तमस्ति तदर्थं गीतापरिवाराः वा अन्याः संस्थाः सन्ति। संस्कृतभारत्याः मूलम् उद्दिष्टमस्ति संस्कृतम्। अतः संस्कृतभाषायाः शुद्धता महत्त्वपूर्णा अस्ति अत्र। भाषा प्रथमम् आवश्यकी, पुनः तत्र धाराप्रवाहेण भाषा आवश्यकी, पुनः तत्र शुद्धता अपि अपेक्षिता अस्ति। बहु अधिकं पाण्डित्यं न आवश्यकं, किन्तु यत्र विभक्ति प्रत्ययानां योजना अस्ति सा सम्यक् भवेत्। तदर्थम् अभ्यासः आवश्यकः। तर्हि येषां बहूनां जनानां तत्र दोषाः भवन्ति ते पुनः एकवारं गीतासोपानं प्रथमभागस्य अध्ययनं कुर्वन्तु। पुनः पुनः कुर्वन्तु। वयं चतुर्थे भागे अस्मः, एतस्य अर्थः न कि वयं सर्वं जानीमः। गीतासोपानं प्रथमभागस्य, द्वितीयभागस्य, तृतीयभागस्य पुस्तकस्य अध्ययनं पुनः पुनः कुर्वन्तु। विभक्तिवल्लरी इति पुस्तकं पुनः पुनः अध्ययनं कुर्वन्तु। विभक्तिवल्लरी इति संस्कृतभारत्याः उत्तमं पुस्तकमस्ति। तत्र दोषाः न भवन्ति। एकः सामान्यदोषः, तत्र प्रातिपदिकस्य उपयोगं वयं कुर्मः, तत्र विभक्तेः उपयोगमेव न कुर्मः। उदाहरणार्थं प्रारम्भः भवति, प्रारम्भः करोमि कथं, प्रारम्भं करोमि, तादृशाः दोषाः भवन्ति सर्वेषां। तत्र अवधानं भवेत्। ततः विभक्तिवल्लरी विषयस्य अध्ययनं कुर्वन्तु। गीतायाः अध्ययनम् इत्युक्ते संस्कृतभारत्याः कृते संस्कृतस्य अध्ययनम्, अतः तद् महत्त्वपूर्णमस्ति। परीक्षायामपि तत्र अवधानम् अधिकम् आवश्यकमस्ति। गीतायां किं तत्त्वज्ञानमस्ति तस्य विषये किञ्चित् अधिकं न्यूनं भवति तर्हि समस्या नास्ति, किन्तु भाषा शुद्धा भवेत्, धाराप्रवाहेण भवेत्, अत्र महत्त्वम् अस्ति परीक्षायाम्। अन्यथा गीतां सम्यक् जानाति, मराठी मध्ये सम्यक् उत्तमरीत्या पाण्डित्यं दर्शयितुं शक्नोति, तथापि परीक्षायाम् उत्तीर्णः न भवति। इति अहं स्पष्टतया वदामि। अत्र अस्माकं मूलम् उद्दिष्टमस्ति संस्कृतं सम्यक् भवेत्। अतः तस्य उपरि इदानीं गीतायाः अध्ययनं नूनं करोति तर्हि शक्यते, किन्तु संस्कृतस्य अध्ययनम् अधिकं, पुनः सम्भाषणस्य अध्ययनम् आवश्यकमस्ति। तस्य पुनः पुनः सम्भाषणम् आवश्यकमस्ति। तदर्थं किं करणीयं, साप्ताहिकमेलनं प्रति गन्तव्यमेव। साप्ताहिकमेलनं कुर्वन्तु एव सर्वे। गच्छन्ति वा, किमपि दायित्वमपि स्वीकुर्वन्तु। संस्कृतभारत्याः दायित्वं स्वीकरणीयमेव, अन्यथा कोऽपि लाभः नास्ति एतस्य, सर्वं व्यर्थम्। किमस्ति, केवलं अस्माकं मूलम् उद्दिष्टमस्ति संस्कृतभाषा पुनः एकवारं राष्ट्रभाषा भवेत्, सर्वेषां जनानां मुखे भवेत्। यदि अस्माकमेव मुखे न भवति सा भाषा तर्हि कः लाभः। एतत् सर्वं यदस्ति गीतायाः अध्ययनम्, एतत् सर्वं संस्कृतस्य वर्धनार्थमस्ति। गीतायाः वर्धनार्थं संस्कृतं नास्ति। एतः महत्त्वपूर्णः विषयः। अतः सर्वैः किमपि तु दायित्वं स्वीकरणीयमेव। एतावत् यदि न स्वीकृतम् अस्ति तर्हि अद्य एव सर्वे जानन्ति वा स्वस्य जनपदे कः संयोजकः अस्ति, कः न जानाति इति वदतु। मम जनपदे केन सह सम्पर्कः करणीयः अहं न जानामि इति तादृशः कोऽपि अस्ति वा? मम जनपदे केन सह सम्पर्कः करणीयः अहं न जानामि।
अस्तु, तादृशः कोऽपि नास्ति तर्हि सर्वे जानन्ति जनपदसंयोजकः कः अस्ति। तेन सम्पर्कः करणीयः एव अद्य एव सायं पर्यन्तं, श्वः पर्यन्तं सर्वेषां कृते दायित्वम् अत्यावश्यकमस्ति, अन्यथा परीक्षायाम् अनुमतिः न दीयते इति स्पष्टतया वदामि। यदि परीक्षां दातुम् इच्छन्ति तर्हि दायित्वम् आवश्यकं, तत्र पृच्छते दायित्वम् अस्ति वा नास्ति संस्कृतभारत्याः। अन्यथा केवलं स्वस्य कृते, ये केवलं स्वस्य कृते पचन्ति, भगवान् स्वयमेव तत्र तृतीयाध्याये किम् उक्तमस्ति भगवता, भगवान् स्वयं वदति ये पचन्त्यात्मकारणात् ते किं कुर्वन्ति, अघायं खा किं पापं खादयन्ति तर्हि तत्र पुनः तैर्दत्तान प्रदायेभ्य य भुङ्क्ते तेन एव स, केवलं यः स्वस्य कृते केवलं स्वीकरोति, स्वस्य कृते एव करोति, अन्येषां कृते किमपि न ददाति वा देवता प्रसन्ना भूत्वा यद्यद् ददाति तस्य किमपि न प्रतिददाति, सः कीदृशः अस्ति, भगवान् वदति कीदृशः सः, स्तेनः एव सः। तृतीय अध्याये पश्यन्तु, 13 श्लोकः। तर्हि सः चोरः, वयं न चोरः, अतः प्रतिदातव्यं, यत्र यत्र प्राप्तमस्ति सर्वं दातव्यं। तदर्थं किं करणीयं, दायित्वं स्वीकरणीयं संस्कृतभारत्याः। कदा, अद्य एव। अस्तु, अत्र स्थगयामः। तर्हि कोऽपि न भवेत् अनन्तरं, यदि अहं श्वः अग्रिमे वर्गे अहं पृच्छामि के संस्कृतभारत्याः येषां दायित्वम् अस्ति, येषां दायित्वं नास्ति ते वर्गं न आगच्छेयुः, तेषां कृते परीक्षा अपि नास्ति, वर्गः अपि नास्ति। ये संस्कृतभारत्याः दायित्ववन्तः सन्ति तेषां कृते एव एते वर्गाः सन्ति इति स्पष्टतया मया उक्तमस्ति। अस्तु, अत्र एव स्थगयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शान्तिः। अस्तु, धन्यवादः, पुनर्मिलामः। धन्यवाद आचार्य। धन्यवादः। धन्यवादः। राम राम।